ॐ श्रौत्रार्हन्ति चणैर्गुण्यैर्महर्षिभिरहर्दिवन्तोऽष्टूयमानोऽप्यगुणो विभुर्विजयते तरां पूर्वार्धे कथितास्तुर्यपञ्चमाध्यायवर्तिनः प्रत्यया अथ कथ्यन्ते तृतीयाध्यायगोचराः। नमः सर्वेभ्यः श्रोतृभ्यः। अस्माभिः गतपाठे यद्यत् पठितं तद् एकवारं स्मरामः। वयं वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य तत्र तिङन्तेच्चुरादिप्रकरणं पठन्तः स्मः। प्रकरणस्यास्य अस्माकं क्रमे तत्र त्रयोविंशतितमः पाठः गतपाठः प्रवृत्तः। अस्मिन् पाठे तत्र सर्वादौ तावत् बुक्कभषणे इति धातोः अवशिष्टानि रूपाणि, ततः शब्द उपसर्गादाविष्कारे च इति धातुः पठितः। चादभाषणे भवति इत्युक्तं कणनिमीलने इति च तदनन्तरं धातुः पठितः। अत्र णौञ्चङ्ग्युपधायाः ह्रस्वः इति विधानस्य विकल्पार्थं वार्तिकं पठितं काण्यादीनां वा इति। अतः अचीकणत् अचीकाणत् इति रूपभेदः दृष्टः। काण्यादयः षट् इति व्याख्यात्र परिगणिताः, ते च अग्रे अग्रे तत्र तत्र धातवः उपस्थिताः भविष्यन्ति। ततः जभिनाशने, शूदक्षरणे, जसुताडने, पशबन्धने इति एते अपि अन्ये धातवः पठिताः। अमरोगे इति अयं धातुः पठ्यमानः वर्तते। अस्मिन् विषये तत्र स्मारितं यत् जनीजुरुष इत्यादि सूत्रद्वारा मित्त्वं यद्भवति स्म, प्राप्तं यदासीत् तस्य निषेधः क्रियते। नान्येमितो अहेतौ इति गणसूत्रेण हेतुमण्यन्तस्यापि न कम्यमि च माम् इत्यनेन निषेधः भवति इति तत्र उक्तम्। अस्य आमयति, आमयतः इत्यादीनि रूपाणि तत्र लोटलकारं यावत् अस्माभिः उक्तानि, इतः अग्रिमाणि रूपाणि वक्तव्यानि सन्ति। गतपाठस्य अन्ते व्याख्यायाः पङ्क्तयः इत्थम् अस्माभिः पठिताः। आविष्कारे इत्येवेति काण्यादीनामिति इदं वार्तिकं भ्राजभासभाष इति सूत्रे भाष्ये पठितम्। काणि राणि श्राणि भाणि हेठि लोपयः षट्काण्यादयः इति भाष्यम्। अचीकणदिति ह्रस्वत्वपक्षे लघुवरत्वाद् अभ्यासस्य सन्वत्वमिति भावः इति एतावत्पर्यन्तः च व्याख्यायाः भागः अस्माभिः पठितः। एतावान् विशेषः प्रवृत्तः गते त्रयोविंशे पाठे। अधुना तावत् अस्माकं क्रमे चुरादिप्रकरणस्यास्य चतुर्विंशतितमः पाठः आरब्धो भवति। चतुर्विंशतितमे अस्मिन् पाठे तत्र आदौ तावत् अस्माभिः लङः रूपाणि वक्तव्यानि सन्ति। तत्र लङि परस्मैपदपक्षे तदेव, नाम अत्र आडजादीनाम् आडश्च इति अपि स्मर्तव्यम्। अतः परस्मैपदपक्षे रूपाणि भवन्ति आमयत्, आमये, आमयताम्, आमयन्, आमयः, आमयतम्, आमयत, आमयम्, आमयाव, आमयाम। आत्मनेपदपक्षे
आमयत आमयेताम् आमयन्त आमयस्व आमयेथाम् आमयध्वम् आमये आमयावहि आमयामहि विधिलिङ्गि आमयेत् आमयेताम् आमयेयुः आमयेः आमयेतम् आमयेत आमयेयम् आमयेव आमयेम आत्मनेपदपक्षे आमयेत आमयेयाताम् आमयेरन् आमयेथाः आमयेयाथाम् आमयेध्वम् आमयेय आमयेवहि आमयेमहि आत्मनेपदपक्षे आमयीषीष्ट आमयीषीयास्ताम् आमयीषीरन् आमयीषीष्ठाः आमयीषीयास्थाम् आमयीषीध्वम् आमयीषीय आमयीषीवहि आमयीषीमहि लुङि परस्मैपदपक्षे आमिमत् आमिमताम् आमिमन् आमिमः आमिमतम् आमिमत आमिमम् आमिमाव आमिमाम आत्मनेपदपक्षे आमिमत आमिमयेताम् आमिमन्त आमिमथाः आमिमेथाम् आमिमध्वम् आमिमे आमिमावहि आमिमामहि लृङि परस्मैपदपक्षे आमयिष्यत् आमयिष्यताम् आमयिष्यन् आमयिष्यः आमयिष्यतम् आमयिष्यत आमयिष्यम् आमयिष्याव आमयिष्याम आत्मनेपदपक्षे आमयिष्यत आमयिष्येताम् आमयिष्यन्त आमयिष्यथाः आमयिष्येथाम् आमयिष्यध्वम् आमयिष्ये आमयिष्यावहि आमयिष्यामहि इति इमानि अत्र रूपाणि भवन्ति ततः अग्रे इदानीं धातुः द्रष्टव्यः अस्ति अग्रे कथयति मूले चाटस्फुटभेदने एवं खलु अत्र व्याख्याता कथयति शशपोरिति मूले पश्यामः विकासे शशपोः स्फुटति स्फोटते इत्युक्तम् शविकरणे शब्दिकरणे चेत्यर्थः श नाम भुवादि शविकरणः नाम भुवादिगणः नैव शविकरणः नाम तुदादिगणः शब्दिकरणः नाम भुवादिगणः इति एवं किल अस्तु एवं तर्हि चाटा धातोः रूपाणि आदौ वदामः णिचि क्षन्तव्यः सत्यं णिचि उपधा वृद्धौ चाटि इति धातुः सिद्धः भवति अस्य लटि परस्मैपदपक्षे चाटयति चाटयतः चाटयन्ति चाटयसि चाटयथः चाटयथ चाटयामि चाटयावः चाटयामः आत्मनेपदपक्षे चाटयते चाटयेते चाटयन्ते चाटयसे चाटयेथे चाटयिद्वे चाटये चाटयावहे चाटयामहे लिटि परस्मैपदपक्षे चाटयाञ्चकार चाटयाञ्चक्रतुः चाटयाञ्चक्रुः चाटयाञ्चकर्थ चाटयाञ्चक्रतुः चाटयाञ्चक्र चाटयाञ्चकार चाटयाञ्चकर चाटयाञ्चकृव चाटयाञ्चकृम भुवः अनुप्रयोगे चाटयाम्बभूव चाटयाम्बभूवतुः चाटयाम्बभूवुः चाटयाम्बभूविथ चाटयाम्बभूवथुः चाटयाम्बभूव चाटयाम्बभूव चाटयाम्बभूविव चाटयाम्बभूविम असः अनुप्रयोगे चाटयामास चाटयामासतुः चाटयामासुः चाटयामासिथ चाटयामासथुः चाटयामास चाटयामास चाटयामासिव चाटयामासिम आत्मनेपदपक्षे चाटयाञ्चक्रे चाटयाञ्चक्राते चाटयाञ्चक्रिरे चाटयाञ्चकृषे चाटयाञ्चक्राथे चाटयाञ्चकृड्वे चाटयाञ्चक्रे चाटयाञ्चकृवहे चाटयाञ्चकृमहे लुटि परस्मैपदपक्षे चाटयिता चाटयितारौ चाटयितारः चाटयिता चाटयितासि चाटयितास्थः चाटयितास्थ चाटयितास्मि चाटयितास्वः चाटयितास्मः आत्मनेपदपक्षे चाटयिता चाटयितारौ चाटयितारः चाटयितासे चाटयितासाथे चाटयिताध्वे चाटयिताहे चाटयितास्वहे चाटयितास्महे एवं किल ततः लृटि परस्मैपदपक्षे
चाटयिष्यति चाटयिष्यतः चाटयिष्यन्ति चाटयिष्यसि चाटयिष्यथः चाटयिष्यथः चाटयिष्यामि चाटयिष्यावः चाटयिष्यामः। आत्मनेपदपक्षे चाटयिष्यते चाटयिष्येते चाटयिष्यन्ते चाटयिष्यसे चाटयिष्येथे चाटयिष्यध्वे चाटयिष्ये चाटयिष्यावहे चाटयिष्यामहे। लोटिपरस्मैपदपक्षे चाटयतु चाटयतात् चाटयतां चाटयन्तु चाटय चाटयतात् चाटयतं चाटयत चाटयानि चाटयाव चाटयाम। आत्मनेपदपक्षे चाटयतां चाटयेतां चाटयन्तां चाटयस्व चाटयेथां चाटयध्वं चाटयै चाटयावहै चाटयामहै। लङिपरस्मैपदपक्षे अचाटयत् अचाटयताम् अचाटयन् अचाटयः अचाटयतम् अचाटयत अचाटयम् अचाटयाव अचाटयाम। आत्मनेपदपक्षे अचाटयत अचाटयेताम् अचाटयन्त अचाटयथाः अचाटयेथाम् अचाटयध्वम् अचाटये अचाटयावहि अचाटयामहि। विधिलिङ्गिपरस्मैपदपक्षे चाटयेत् चाटयेतां चाटयेयुः चाटयेः चाटयेतं चाटयेत चाटयेयं चाटयेव चाटयेम। आत्मनेपदपक्षे चाटयेत चाटयेयातां चाटयेरन् चाटयेथाः चाटयेयाथां चाटयेध्वं चाटयेय चाटयेवहि चाटयेमहि। इति विधिलिङ्गि। आशीलिङ्गि चाट्यात् चाट्यास्तां चाट्यासुः चाट्याः चाट्यास्तं चाट्यास्त चाट्यासं चाट्यास्व चाट्यास्म। आत्मनेपदपक्षे चाटयिषीष्ट चाटयिषीयास्तां चाटयिषीरन् चाटयिषीष्ठाः चाटयिषीयास्तां चाटयिषीध्वं चाटयिषीय चाटयिषीवहि चाटयिषीमहि। ततः लुङिपरस्मैपदपक्षे अचीचटत् अचीचटताम् अचीचटन् अचीचटः अचीचटतम् अचीचटत अचीचटम् अचीचटाव अचीचटाम। आत्मनेपदपक्षे अचीचटत अचीचटेताम् अचीचटन्त अचीचटथाः अचीचटेथाम् अचीचटध्वम् अचीचटे अचीचटावहि अचीचटामहि। लृङिपरस्मैपदपक्षे अचाटयिष्यत् अचाटयिष्यताम् अचाटयिष्यन् अचाटयिष्यः अचाटयिष्यतम् अचाटयिष्यत अचाटयिष्यम् अचाटयिष्याव अचाटयिष्याम। आत्मनेपदपक्षे अचाटयिष्यत अचाटयिष्येताम् अचाटयिष्यन्त अचाटयिष्यथाः अचाटयिष्येथाम् अचाटयिष्यध्वम् अचाटयिष्ये अचाटयिष्यावहि अचाटयिष्यामहि। इति अत्र रूपाणि भवन्ति। अग्रे धातुः भवति स्फुट भेदनार्थकः एव। तस्य णिचि लघुपदगुणे च सति स्फोटि इति धातुः सम्पन्नः भवति। अस्य लटि परस्मैपदपक्षे स्फोटयति स्फोटयतः स्फोटयन्ति स्फोटयसि स्फोटयथः स्फोटयथ स्फोटयामि स्फोटयाव स्फोटयाम। आत्मनेपदपक्षे स्फोटयते स्फोटयेते स्फोटयन्ते स्फोटयसे स्फोटयेथे स्फोटयध्वे स्फोटये स्फोटयावहे स्फोटयामहे। लिटि परस्मैपदपक्षे स्फोटयाञ्चकार स्फोटयाञ्चक्रतुः स्फोटयाञ्चक्रुः स्फोटयाञ्चकर्थ स्फोटयाञ्चक्रतुः स्फोटयाञ्चक्र स्फोटयाञ्चकार स्फोटयाञ्चकर स्फोटयाञ्चक्रुव स्फोटयाञ्चक्रुम। इति रूपाणि। भुवि लिटि स्फोटयां बभूव स्फोटयां बभूवतुः स्फोटयां बभूवुः स्फोटयां बभूविथ स्फोटयां बभूवथुः स्फोटयां बभूव स्फोटयां बभूव स्फोटयां बभूविव स्फोटयां बभूविम। ततः असि भुवि स्फोटयामास स्फोटयामासतुः स्फोटयामासुः स्फोटयामासिथ स्फोटयामासथुः स्फोटयामास स्फोटयामास स्फोटयामासिव स्फोटयामासिम। इति एवं रूपाणि भवन्ति। आत्मनेपदपक्षे चक्रे स्फोटयाञ्चक्राते स्फोटयाञ्चक्रिरे स्फोटयाञ्चकृषे स्फोटयाञ्चक्राथे स्फोटयाञ्चकृड्वे स्फोटयाञ्चक्रे स्फोटयाञ्चक्रुवहे स्फोटयाञ्चक्रुमहे।
ततः लुटि परस्मैपदपक्षे स्फोटयिता स्फोटयितारौ स्फोटयितारः स्फोटयितासि स्फोटयितास्थः स्फोटयितास्थः स्फोटयितास्मि स्फोटयितास्वः स्फोटयितास्मः आत्मनेपदपक्षे स्फोटयिता स्फोटयितारौ स्फोटयितारः स्फोटयितासे स्फोटयितासाथे स्फोटयिताद्वे स्फोटयिताहे स्फोटयितास्वहे स्फोटयितास्महे ततः लोटि परस्मैपदपक्षे स्फोटयतु स्फोटयतात् स्फोटयतां स्फोटयन्तु स्फोटय स्फोटयतात् स्फोटयतं स्फोटयत स्फोटयानि स्फोटयाव स्फोटयाम ततः आत्मनेपदपक्षे स्फोटयतां स्फोटयेतां स्फोटयन्तां स्फोटयस्व स्फोटयेथां स्फोटयध्वं स्फोटयै स्फोटयावहै स्फोटयामहै लङि परस्मैपदपक्षे अस्फोटयत् अस्फोटयताम् अस्फोटयन् अस्फोटयः अस्फोटयतम् अस्फोटयत अस्फोटयम् अस्फोटयाव अस्फोटयाम आत्मनेपदपक्षे अस्फोटयत अस्फोटयेताम् अस्फोटयन्त अस्फोटयथाः अस्फोटयेथाम् अस्फोटयध्वम् अस्फोटये अस्फोटयावहि अस्फोटयामहि ततः विधिलिङ्गि परस्मैपदपक्षे स्फोटयेत् स्फोटयेतां स्फोटयेयुः स्फोटयेः स्फोटयेतं स्फोटयेत स्फोटयेयं स्फोटयेव स्फोटयेम आत्मनेपदपक्षे स्फोटयेत स्फोटयेयातां स्फोटयेरन् स्फोटयेथाः स्फोटयेयाथां स्फोटयेध्वं स्फोटयेय स्फोटयेवहि स्फोटयेमहि आशीर्लिङ्गि परस्मैपदपक्षे स्फोट्यात् स्फोट्यास्तां स्फोट्यासुः स्फोट्याः स्फोट्यास्तं स्फोट्यास्ता स्फोट्यासं स्फोट्यास्व स्फोट्यास्म आत्मनेपदपक्षे स्फोटयिषीष्ट स्फोटयिषीयास्तां स्फोटयिषीरन् स्फोटयिषीष्ठाः स्फोटयिषीयास्थां स्फोटयिषीढ्वं स्फोटयिषीय स्फोटयिषीवहि स्फोटयिषीमहि लुङि परस्मैपदपक्षे अपुस्फुटत् अपुस्फुटताम् अपुस्फुटन् अपुस्फुटः अपुस्फुटतम् अपुस्फुटत अपुस्फुटम् अपुस्फुटाव अपुस्फुटाम आत्मनेपदपक्षे अपुस्फुटत अपुस्फुटेताम् अपुस्फुटन्त अपुस्फुटथाः अपुस्फुटेथाम् अपुस्फुटध्वम् अपुस्फुटे अपुस्फुटावहि अपुस्फुटामहि ततः लृङि परस्मैपदपक्षे अस्फोटयिष्यत् अस्फोटयिष्यताम् अस्फोटयिष्यन् अस्फोटयिष्यः अस्फोटयिष्यतम् अस्फोटयिष्यत अस्फोटयिष्यम् अस्फोटयिष्याव अस्फोटयिष्याम ततः आत्मनेपदपक्षे अस्फोटयिष्यत अस्फोटयिष्येताम् अस्फोटयिष्यन्त अस्फोटयिष्यथाः अस्फोटयिष्येथाम् अस्फोटयिष्यध्वम् अस्फोटयिष्ये अस्फोटयिष्यावहै अस्फोटयिष्यामहि इति इमानि रूपाणि अत्र भवन्ति अग्रे धातुः दृश्यते घटसङ्घाते इति किल घाटयति इति कथयति इति भावः अत्र कश्चन विशेषः अग्रे उच्यमानः वर्तते पश्यामः कः विशेषः अस्ति अस्तु तं विशेषं पश्चादेव द्रक्ष्यामः आदौ घटधातोः रूपाणि वदामः ण्यन्तः घाटि इति धातुः सम्पन्नः भवति अस्य लटि परस्मैपदपक्षे घाटयति घाटयतः घाटयन्ति घाटयसि घाटयथः घाटयथ घाटयामि घाटयावः घाटयामः आत्मनेपदपक्षे घाटयते घाटयेते घाटयन्ते घाटयसे घाटयेथे घाटयध्वे घाटये घाटयावहे घाटयामहे लिटि परस्मैपदपक्षे घाटयाञ्चकार घाटयाञ्चक्रतुः घाटयाञ्चक्रुः घाटयाञ्चकर्थ घाटयाञ्चक्रतुः घाटयाञ्चक्र घाटयाञ्चकार घाटयाञ्चकर घाटयाञ्चक्रुव घाटयाञ्चक्रुम आत्मनेपदपक्षे
नैव लिटि भुवि घाटयां बभूव घाटयां बभूवतुः घाटयां बभूवुः घाटयां बभूविथ घाटयां बभूवथुः घाटयां बभूव घाटयां बभूव घाटयां बभूविव घाटयां बभूविम। असः अनुप्रयोगे घाटयामास घाटयामासतुः घाटयामासुः घाटयामासिथ घाटयामासथुः घाटयामास घाटयामास घाटयामासिव घाटयामासिम। ततः भुवः अनुप्रयोगे घाटयां बभूव घाटयां बभूवतुः घाटयां बभूवुः घाटयां बभूविथ घाटयां बभूवथुः घाटयां बभूव घाटयां बभूव घाटयां बभूविव घाटयां बभूविम। असः अनुप्रयोगे घाटयामास घाटयामासतुः घाटयामासुः घाटयामासिथ घाटयामासथुः घाटयामास घाटयामास घाटयामासिव घाटयामासिम। ततः आत्मनेपदपक्षे घाटयाञ्चक्रे घाटयाञ्चक्राते घाटयाञ्चक्रिरे घाटयाञ्चकृषे घाटयाञ्चक्राथे घाटयाञ्चकृढ्वे घाटयाञ्चक्रे घाटयाञ्चक्रुवहे घाटयाञ्चक्रुमहे। लुटि परस्मैपदपक्षे घाटयिता घाटयितारौ घाटयितारः घाटयितासि घाटयितास्थः घाटयितास्थ घाटयितास्मि घाटयितास्वः घाटयितास्मः। आत्मनेपदपक्षे घाटयिता घाटयितारौ घाटयितारः घाटयितासे घाटयितासाथे घाटयिताध्वे घाटयिताहे घाटयितास्वहे घाटयितास्महे। लृटि परस्मैपदपक्षे घाटयिष्यति घाटयिष्यतः घाटयिष्यन्ति घाटयिष्यसि घाटयिष्यत्थः घाटयिष्यथ घाटयिष्यामि घाटयिष्यावः घाटयिष्यामः। आत्मनेपदपक्षे घाटयिष्यते घाटयिष्येते घाटयिष्यन्ते घाटयिष्यसे घाटयिष्येथे घाटयिष्यद्वे घाटयिष्ये घाटयिष्यावहे घाटयिष्यामहे। ततः लोटि परस्मैपदपक्षे घाटयतु घाटयतात् घाटयतां घाटयन्तु घाटय घाटयतात् घाटयतं घाटयत घाटयानि घाटयाव घाटयाम। आत्मनेपदपक्षे घाटयतां घाटयेतां घाटयन्तां घाटयस्व घाटयेथां घाटयध्वं घाटयै घाटयावहै घाटयामहै। आत्मनेपदपक्षे नैव लुङि परस्मैपदपक्षे क्षन्तव्यः लङि परस्मैपदपक्षे अघाटयत् अघाटयताम् अघाटयन् अघाटयः अघाटयतम् अघाटयत अघाटयम् अघाटयाव अघाटयाम। आत्मनेपदपक्षे अघाटयत अघाटयेताम् अघाटयन्तः अघाटयथाः अघाटयेथाम् अघाटयध्वम् अघाटये अघाटयावहि अघाटयामहि। विधिलिङ्गि परस्मैपदपक्षे घाटयेत् घाटयेयातां घाटयेरन् घाटयेथाः घाटयेयाथां घाटयेध्वं घाटयेय घाटयेवहि घाटयेमहि। आत्मनेपदपक्षे घाटयेत घाटयेयातां घाटयेरन् घाटयेथाः घाटयेयाथां घाटयेध्वं घाटयेय घाटयेवहि घाटयेमहि। ततः आशीलिङ्गि परस्मैपदपक्षे घाट्यात् घाट्यास्तां घाट्यासुः घाट्याः घाट्यास्तं घाट्यास्त घाट्यासं घाट्यास्व घाट्यास्म। आत्मनेपदपक्षे घाटयीशीष्ट घाटयीशीयास्तां घाटयीशीरन् घाटयीशीष्ठाः घाटयीशीयास्थां घाटयीशीढ्वं घाटयीशीय घाटयीशीवहि घाटयीशीमहि। लुङि परस्मैपदपक्षे अजीघटत् अजीघटताम् अजीघटन् अजीघटः अजीघटतम् अजीघटत अजीघटम् अजीघटाव अजीघटाम। आत्मनेपदपक्षे अजीघटत अजीघटेताम् अजीघटन्त अजीघटथाः अजीघटेथाम् अजीघटध्वम् अजीघटे अजीघटावहि अजीघटामहि। लृङि परस्मैपदपक्षे अघाटयिष्यत् अघाटयिष्यताम् अघाटयिष्यन् अघाटयिष्यः अघाटयिष्यतम् अघाटयिष्यत अघाटयिष्यम् अघाटयिष्याव अघाटयिष्याम। आत्मनेपदपक्षे अघाटयिष्यत अघाटयिष्येताम् अघाटयिष्यन्त अघाटयिष्यथाः अघाटयिष्येथाम् अघाटयिष्यध्वम्
अघाटयिष्ये अघाटयिष्यावहि अघाटयिष्यामहि इति इमानि अत्र रूपाणि भवन्ति। अग्रे व्याख्याता कथयति हन्त्यर्थाश्चेति मूले उक्तं हन्त्यर्थाश्च गणसूत्रम् अस्ति, चुरादिगणसूत्रं। तदेव कथयन् अग्रे गणसूत्रमिदं कथयति हन् हिंसागत्योः इति हन् धातोः हिंसागमनं चार्थः। एतदर्थकाः ये धातवः भ्वादिषु नवसु गणेषु पठिताः ते सर्वेपि चुरादौ पठिताः प्रत्येतव्याः इत्यर्थः। अतीव महत्त्वपूर्णः विषयः अस्ति, अवश्यं स्मरन्तु। एवं खलु हन् धातोः यः अर्थः, कः अर्थः? हिंसा अपि च गतिः। तदर्थे भ्वादिषु नवसु अपि गणेषु ये धातवः पठिताः वर्तन्ते ते चुरादिषु अपि सन्ति इति एतेन गणसूत्रेण उच्यते, कथयति। ततश्च तेभ्यः स्वार्थे निजविपक्षे भवतीति फलितं तदाह नवगण्यामित्यादि मूले पश्यन्तु। नवगण्याम् उक्ताः अपि हन्त्यर्थाः स्वार्थे निचं लभन्ते इत्यर्थः। एवं खलु। अतः अत्र अवधानम् अस्माभिः कर्तव्यम्। हन् इत्यस्य तर्हि ण्यन्तः हानि, हानयति हानयतः हानयन्ति, तर्हि इमानि रूपाणि स्युः वा? स्युरेव, यतोहि गणसूत्रं तथा कथयन्नस्ति। विशेष्य निषेधः कश्चन स्याद्यदि तर्हि तदग्रे पश्यामः। समीचीनम्। अस्तु, अग्रिमं धातुं पश्यामः। अग्रे धातुः वर्तते दिवुमर्दने, मर्दनार्थकः वर्तते। उदित्वादिति मूले उच्यते। उदित्वाद्देवतीत्यपि, नाम तदेव अत्र उदितकरणम् अपि इदितकरणवत् णिचः पाक्षिकत्वलिङ्गं भवति इत्युक्तं खलु। अतः सः विषयः बुद्धौ स्थापनीयः। व्याख्याता कथयति उदितकरणम् उदितो वा इति क्त्वायाम् इडविकल्पार्थं ज्यूत्वा देवित्वा इडभावे ऊठ् इति तु नक्त्वा सेट् इति कित्वनिषेधात् गुण इति स्थितिः। अस्य नित्यण्यन्तत्वे सति णिचाव्यवहितत्वेन क्त्वायामिडविकल्पस्य अप्रसक्तेः उदितकरणं व्यर्थं सज्ञापयति। अस्य दिवुधातोः णिज्विकल्प इति भावः इति उदितां णिज्विकल्पत्वं भवति। तत्र प्रबला युक्तिः एषा अत्र उक्ता वर्तते। अतः उदितामपि णिज्विकल्प, उदितामपि स्वार्थणिज्विकल्पः भवति इत्यत्र किं विनिगमकं? तदर्थं झटिति चुरादिगणे दिवुमर्दने इति धातुम् आगत्य पश्यन्तु। अत्रत्यं सिद्धान्तञ्च व्याख्यायां पश्यन्तु, सर्वापि स्पष्टता भवति। समीचीनम्। अस्तु, अस्य रूपाणि वदामः। आदौ णिच् पक्षे कथयामः। ण्यन्तः लघुपदगुणे च सति, ण्यन्तः लघुपदगुणे सति देवी इति धातुः अयं सम्पद्यते। अस्य लटि परस्मैपदपक्षे देवयति देवयतः देवयन्ति देवयसि देवयथः देवयथ देवयामि देवयावः देवयामः। आत्मनेपदपक्षे देवयते देवयेते देवयन्ते देवयसे देवयेथे देवयध्वे देवये देवयावहे देवयामहे। लिटि देवयाञ्चकार देवयान्, लिटि परस्मैपदे देवयाञ्चकार देवयाञ्चक्रतुः देवयाञ्चक्रुः देवयान् चकर्थ देवयाञ्चक्रतुः देवयाञ्चकार देवयान् चकार देवयाञ्चकर देवयाञ्चक्रुव देवयाञ्चक्रुम। भुवः अनुप्रयोगे देवयां बभूव देवयां बभूवतुः देवयां बभूवुः देवयां बभूविथ देवयां बभूवथुः देवयां बभूव देवयां बभूव देवयां बभूविव देवयां बभूविम। असः अनुप्रयोगे देवयामास देवयामासतुः देवयामासुः देवयामासिथ देवयामासथुः देवयामास देवयामास देवयामासिव देवयामासिम। आत्मनेपदपक्षे देवयाञ्चक्रे देवयाञ्चक्राते देवयाञ्चक्रिरे
देवयाञ्च कृषे देवयाञ्च क्राथे देवयाञ्च कृड्भे देवयाञ्च क्रे देवयाञ्च कृवहे देवयाञ्च कृमहे। लुटिपरस्मैपदपक्षे देवयिता देवयितारौ देवयितारः देवयितासे नैव देवयितासि देवयितास्थः देवयितास्थ देवयितास्मि देवयितास्वः देवयितास्मः। आत्मनेपदपक्षे देवयिता देवयितारौ देवयितारः देवयितासि देवयितास्थः देवयितास्था देवयितास्मि देवयितास्वः देवयितास्मः। आत्मनेपदपक्षे देवयिता देवयितारौ देवयितारः देवयितासे देवयितासाथे देवयिताद्वै देवयिताहे देवयितास्वहे देवयितास्महे। ततः लिटि परस्मैपदपक्षे देवयिष्यति देवयिष्यतः देवयिष्यन्ति देवयिष्यसि देवयिष्यथः देवयिष्यथ देवयिष्यामि देवयिष्यामः देवयिष्यामः। आत्मनेपदपक्षे देवयिष्यते देवयिष्येते देवयिष्यन्ते देवयिष्यसे देवयिष्येथे देवयिष्यद्धे देवयिष्ये देवयिष्यावहे देवयिष्यामहे। ततः लोटिपरस्मैपद नहीं हाँ लोटिपरस्मैपदपक्षे देवयतु देवयतात देवयतां देवयन्तु देवय देवयतात देवयतं देवयता देवयेयं देवयेव देवयेम। ततः आत्मनेपदपक्षे नैव मया पुनः वक्तव्यानि लोटि देवयतु देवयतात देवयतां देवय देवयतात देवयतं देवयानि देवयाव देवयाम। आत्मनेपदपक्षे देवयतां देवयेतां देवयन्तां देवयस्व देवयेथां देवयध्वं देवयै देवयावहै देवयामहै। लङि परस्मैपदपक्षे अदेवयत् अदेवयताम् अदेवयन् अदेवयः अदेवयतम् अदेवयता अदेवयम् अदेवयाव अदेवयाम। आत्मनेपदपक्षे अदेवयता अदेवयेताम् अदेवयन्त अदेवयथाः अदेवयेथाम् अदेवयध्वम् अदेवये अदेवयावहि अदेवयामहि। विधिलिङि परस्मैपदपक्षे देवयेत् देवयेतां देवयेयुः देवयेः देवयेतं देवयेता देवयेयं देवयेव देवयेम। आत्मनेपदपक्षे देवयेता देवयेयातां देवयेरन् देवयेथाः देवयेयाथां देवयेध्वं देवयेय देवयेवहि देवयेमहि। आशीलिङि परस्मैपदपक्षे देव्यात् देव्यास्तां देव्यासुः देव्याः देव्यास्तं देव्यास्त देव्यासं देव्यासं देव्यास्व देव्यास्म। आत्मनेपदपक्षे देवयीशीष्ट देवयीशीयास्तां देवयीशीरन् देवयीशीष्ठाः देवयीशीयास्तां देवयीशीढ्वं देवयीशीय देवयीशीवहि देवयीशीमहि। आशीलिङि एवं देवयीशीमहि इति आशीलिङि उक्तानि। इदानीं लुङि परस्मैपदपक्षे अदीदिवत् अदीदिवत् अदीदिवताम् अदीदिवन् अदीदिवः अदीदिवतम् अदीदिवता अदीदिवम् अदीदिवाव अदीदिवाम। आत्मनेपदपक्षे अदीदिवता अदीदिवेताम् अदीदिवन्त अदीदिवथाः अदीदिवेथाम् अदीदिवध्वम् अदीदिवे अदीदिवावहि अदीदिवामहि। लृङि परस्मैपदपक्षे अदेवयिष्यत् अदेवयिष्यताम् अदेवयिष्यन् अदेवयिष्यः अदेवयिष्यतम् अदेवयिष्यत अदेवयिष्यम् अदेवयिष्याव अदेवयिष्याम। आत्मनेपदपक्षे अदेवयिष्यत अदेवयिष्येताम् अदेवयिष्यन्त अदेवयिष्यथाः अदेवयिष्येथाम् अदेवयिष्यध्वम् अदेवयिष्य अदेवयिष्यावहि अदेवयिष्यामहि। ततः उदितकरणसामर्थ्यात् अस्य निजभावपक्षे अपि रूपाणि भवन्ति इत्युक्तमेव। तथा चेत् अस्य लटि देवति देवतः देवन्ति देवसि देवत्थः देवथा देवामि देवावः देवामः। एवं खलु। अपि च लिटि दिदेव दिदिवतुः दिदिवुः दिदेविथ दिदिवथुः दिदिव दिदेव दिदिव दिदिविव दिदिविम। लुटि देशिता देशितारौ देविता देवितारौ देवितारः देवितासि देवितास्थः देवितास्था देवितास्मि देवितास्वः देवितास्मः। लृटि देविष्यति देविष्यतः देविष्यन्ति देविष्यसि देविष्यतः देविष्यथ
देविष्यामि देविष्यावः देविष्यामः। लोटि देवतुः देवतां देवतां देवन्तु देवदेवता देवदेवतं देवतां देवता देवं देवाव देवानि देवानिव। लोटि उत्तमपुरुषे देवानि देवाव देवाम। लङि अदेवत् अदेवताम् अदेवन् अदेवः अदेवतम् अदेवता अदेवम् अदेवाव अदेवाम। आशीलिङ्गि देवेत् देव्यास्तां देव्यासुः देवेः देव्यास्तं देव्यास्त देव्यासं देव्यास्व देव्यास्म। लृङि आम् आशीलिङ्गि अधुना विधिलिङ्गि सम्पन्नानि खलु। अधुना आशीलिङ्गि दिव्या दिव्यास्तां दिव्यासुः दिव्याः दिव्यास्तं दिव्यास्त दिव्यासं दिव्यास्व दिव्यास्म। लुङि अदेवीत् अदेवीत् अदेविष्टाम् अदेविषुः अदेवीः अदेविष्टम् अदेविष्टा अदेविषम् अदेविष्व अदेविष्म। लृङि अदेविष्यत् अदेविष्यताम् अदेविष्यन् अदेविष्यः अदेविष्यतम् अदेविष्यता अदेविष्यम् अदेविष्याव अदेविष्याम। अग्रिमः धातुः वर्तते अर्ज इति। अस्मात् णिचि सति अर्जि इति धातुः सिद्धः भवति। अयं प्रतियत्ने इति अर्थे भवति। अर्ज प्रतियत्ने कथयति अयम् अर्थान्तरेपि नाम अयम् अर्थान्तरेपि वर्तते। नाम द्रव्यम् अर्जयति नाम अर्जनं कस्यचित् वस्तुनः आसादनं सम्प्राप्तिः। तादृशे अर्थे अपि अयं धातुः वर्तते इति भावः। अस्तु, अस्य लटिपरस्मैपदपक्षे अर्जयति अर्जयतः अर्जयन्ति अर्जयसि अर्जयत्थः अर्जयथा अर्जयामि अर्जयावः अर्जयामः। आत्मनेपदपक्षे अर्जयते अर्जयेते अर्जयन्ते अर्जयसे अर्जयेथे अर्जयध्वे अर्जये अर्जयावहे अर्जयामहे। ततः लिटिपरस्मैपदपक्षे अर्जयाञ्चकार अर्जयाञ्चक्रतुः अर्जयाञ्चक्रुः अर्जयाञ्चकर्थ अर्जयाञ्चक्रतुः अर्जयाञ्चक्र अर्जयाञ्चकार अर्जयाञ्चक्र अर्जयाञ्चकृव अर्जयाञ्चकृम। भुवि लिटि अर्जयां बभूव अर्जयां बभूवतुः अर्जयां बभूवुः अर्जयां बभूविथ अर्जयां बभूवथुः अर्जयां बभूव अर्जयां बभूव अर्जयां बभूविव अर्जयां बभूविम। ततः असः असि लिटि अर्जयामास अर्जयामासतुः अर्जयामासुः अर्जयामासिथ अर्जयामासतुः अर्जयामास अर्जयामास अर्जयामासिव अर्जयामासिम। ततः आत्मनेपदपक्षे अर्जयाञ्चक्रे अर्जयाञ्चक्राते अर्जयाञ्चक्रिरे अर्जयाञ्चकृषे अर्जयाञ्चक्राथे अर्जयाञ्चकृड्भे अर्जयाञ्चक्रे अर्जयाञ्चकृभे अर्जयाञ्चकृमहे। ततः लुटिपरस्मैपदपक्षे अर्जयिता अर्जयितारौ अर्जयितारः अर्जयितासि अर्जयितास्थः अर्जयितास्थ अर्जयितास्मि अर्जयितास्वः अर्जयितास्मः। इति लुटिपरस्मैपदपक्षे। आत्मनेपदपक्षे अर्जयिता अर्जयितारौ अर्जयितारः अर्जयितासे अर्जयितासाथे अर्जयिताध्वे अर्जयिताहे अर्जयितास्वहे अर्जयितास्महे इति इमानि रूपाणि भवन्ति। लृटिपरस्मैपदपक्षे अर्जयिष्यति अर्जयिष्यतः अर्जयिष्यन्ति अर्जयिष्यसि अर्जयिष्यथः अर्जयिष्यथ अर्जयिष्यामि अर्जयिष्यावः अर्जयिष्यामः। आत्मनेपदपक्षे अर्जयिष्यते अर्जयिष्येते अर्जयिष्यन्ते अर्जयिष्यसे अर्जयिष्येथे अर्जयिष्यध्वे अर्जयिष्ये अर्जयिष्यावहे अर्जयिष्यामहे। लोटिपरस्मैपदपक्षे अर्जयतु अर्जयतात् अर्जयताम् अर्जयन्तु अर्जय अर्जयतात् अर्जयतम् अर्जयता अर्जयानि अर्जयाव अर्जयाम। आत्मनेपदपक्षे अर्जये अर्जयताम् अर्जयेताम् अर्जयन्ताम् अर्जयस्व अर्जयेथाम् अर्जयध्वम् अर्जयै अर्जयावहै अर्जयामहै। लङि आडजादीनाम् आटश्च इति स्मर्तव्यं। परस्मैपदपक्षे आर्जयत् आर्जयताम् आर्जयन् आर्जयः आर्जये आर्जयतम् आर्जयत
आर्ज आर्जयम् आर्जयाव आर्जयाम आत्मनेपदपक्षे आर्जयता आर्जयेताम् आर्जयन्त आर्जयथाः आर्जयेथाम् आर्जयध्वम् आर्जये आर्जयावहि आर्जयामहि विधिलिङ्गिपरस्मैपदपक्षे अर्जयेत् अर्जयेताम् अर्जयेयुः अर्जयेः अर्जयेतम् अर्जयेत अर्जयेयम् अर्जयेव अर्जयेम आत्मनेपदपक्षे अर्जयेत अर्जयेयाताम् अर्जयेरन् अर्जयेथाः अर्जयेयाथाम् अर्जयेध्वम् अर्जयेय अर्जयेवहि अर्जयेमहि आशीर्लिङ्गिपरस्मैपदपक्षे अर्जात् अर्जास्ताम् अर्जासुः अर्जाः अर्जास्तम् अर्जास्त अर्जासम् अर्जास्व अर्जास्म आत्मनेपदपक्षे अर्जयीषीष्ट अर्जयीषीयास्ताम् अर्जयीषीर्न् अर्जयीषीष्ठाः अर्जयीषीयास्थाम् अर्जयीषीध्वम् अर्जयीषीय अर्जयीषीवहि अर्जयीषीमहि ततः अग्रे लुङिपरस्मैपदपक्षे आर्जिजत् आर्जिजताम् आर्जिजन् आर्जिजः आर्जिजतम् आर्जिजत आर्जिजम् आर्जिजाव आर्जिजाम आत्मनेपदपक्षे आर्जिजत आर्जिजेताम् आर्जिजन्त आर्जिजथाः आर्जिजेथाम् आर्जिजध्वम् आर्जिजे आर्जिजावहि आर्जिजामहि लृङिपरस्मैपदपक्षे आर्जयिष्यत् आर्जयिष्यताम् आर्जयिष्यन् आर्जयिष्यः आर्जयिष्यतम् आर्जयिष्यत आर्जयिष्यन् आर्जयिष्याव आर्जयिष्याम आत्मनेपदपक्षे आर्जयिष्यत आर्जयिष्येताम् आर्जयिष्यन्त आर्जयिष्यथाः आर्जयिष्येथाम् आर्जयिष्यध्वम् आर्जयिष्ये आर्जयिष्यावहि आर्जयिष्यामहि इति इमानि रूपाणि भवन्ति ततः अग्रे धातुः दृश्यते घुषिरविशब्दने घोषयति इति रूपं दृश्यते मूले यतः णिचि परतः लघुपदगुणे सति घोषि इति रूपं भवति धातुः ण्यन्तः सम्पद्यते इर इति एतावतः भागस्य तु इर इतसंज्ञावाच्या इत्यनेन इतसंज्ञा भवति तत्र व्याख्याता कथयति विशब्दनं शब्देन स्वाभिप्रायाविष्करणं प्रतिज्ञानं च भ्वादौ तु अयं धातुः अविशब्द एवम् अयं धातुः अविशब्दनार्थकः पठितः घोषयति अग्रे कथयति शब्देन स्वाभिप्रायम् आविष्करोति इत्यर्थः प्रतिजानीते इति वा लिङ्गादिति अग्रे कश्चन विशेषः वक्ष्यते तद् विशेषम् आदौ रूपाणि कथयामः तदनन्तरं पठिष्यामः लटिपरस्मैपदपक्षे घोषयति घोषयतः घोषयन्ति घोषयसि घोषयर्थः घोषयतः घोषयामि घोषयावः घोषयामः आत्मनेपदपक्षे घोषयते घोषयेते घोषयन्ते घोषयसे घोषयेथे घोषयध्वे घोषये घोषयावहे घोषयामहे लिटिपरस्मैपदपक्षे घोषयाञ्चकार घोषयाञ्चक्रतुः घोषयाञ्चक्रुः घोषयाञ्चकर्थ घोषयाञ्चक्रतुः घोषयाञ्चक्र घोषयाञ्चकार घोषयाञ्चकर घोषयाञ्चकृप घोषयाञ्चकृम भुवः अनुप्रयोगे घोषयां बभूव घोषयां बभूवतुः घोषयां बभूवुः घोषयां बभूविध घोषयां बभूवथुः घोषयां बभूव घोषयां बभूव घोषयां बभूविव घोषयां बभूविम असः अनुप्रयोगे घोषयामास घोषयामासतुः घोषयामासुः घोषयामासिथ घोषयामासथुः घोषयामास घोषयामास घोषयामासिव घोषयामासिम आत्मनेपदपक्षे घोषयाञ्चक्रे घोषयाञ्चक्राते घोषयाञ्चक्रिरे घोषयाञ्चकृषे घोषयाञ्चक्राथे घोषयाञ्चकृढ्वे घोषयाञ्चक्रे घोषयाञ्चकृभे घोषयाञ्चकृमहे
ततः लुटि परस्मैपदपक्षे घोषयान् नैव लुटि परस्मैपदपक्षे घोषयिता घोषयितारौ घोषयितारः घोषयितासि घोषयितास्थः घोषयितास्था घोषयितास्मि घोषयितास्वः घोषयितास्मः आत्मनेपदपक्षे घोषयिता घोषयितारौ घोषयितारः घोषयितासे घोषयितासाथे घोषयिताध्वे घोषयिताहे घोषयितास्वहे घोषयितास्महे लृटि परस्मैपदपक्षे घोषयिष्यति घोषयिष्यतः घोषयिष्यन्ति घोषयिष्यसि घोषयिष्यथः घोषयिष्यथ घोषयिष्यामि घोषयिष्यावः घोषयिष्यामः आत्मनेपदपक्षे घोषयिष्यते घोषयिष्येते घोषयिष्यन्ते घोषयिष्यसे घोषयिष्येथे घोषयिष्यध्वे घोषयिष्ये घोषयिष्यावहे घोषयिष्यामहे लोटि परस्मैपदपक्षे घोषयतु घोषयतात् घोषयतान् घोषयन्तु घोषय घोषयतात् घोषयतं घोषयत घोषयाणि घोषयाव घोषयाम आत्मनेपदपक्षे घोषयतां घोषयेतां घोषयन्तां घोषयस्व घोषयेथां घोषयध्वं घोषयै घोषयावहै घोषयामहै लङि परस्मैपदपक्षे अघोषयत् अघोषयताम् अघोषयन् अघोषयः अघोषयतम् अघोषयत अघोषयम् अघोषयाव अघोषयाम आत्मनेपदपक्षे अघोषयत अघोषयेताम् अघोषयन्त अघोषयथाः अघोषयेथाम् अघोषयध्वम् अघोषये अघोषयावहि अघोषयामहि विधिनिः परस्मैपदपक्षे घोषयेत् घोषयेतां घोषयेयुः घोषयेः घोषयेतं घोषयेत घोषयेयं घोषयेव घोषयेम आत्मनेपदपक्षे घोषयेत घोषयेयातां घोषयेरन् घोषयेथः घोषयेयाथां घोषयेध्वं घोषयेय घोषयेवहि घोषयेमहि आशीरिः परस्मैपदपक्षे घोष्यात् घोष्यास्तां घोष्यासुः घोष्याः घोष्यास्तं घोष्यास्ता घोष्यासं घोष्यास्व घोष्यास्म आत्मनेपदपक्षे घोषयिषीष्ट घोषयिषीयास्तां घोषयिषीरन् घोषयिषीष्ठाः घोषयिषीयास्थां घोषयिषीढ्वं घोषयिषीय घोषयिषीवहि घोषयिषीमहि लुङि परस्मैपदपक्षे अजूघुषत् अजूघुषताम् अजूघुषन् अजूघुषः अजूघुषतम् अजूघुषत अजूघुषम् अजूघुषाव अजूघुषाम आत्मनेपदपक्षे अजूघुषत अजूघुषेताम् अजूघुषन्त अजूघुषथाः अजूघुषेथाम् अजूघुषध्वम् अजूघुषे अजूघुषावहि अजूघुषामहि लृङि परस्मैपदपक्षे अघोषयिष्यत् अघोषयिष्यताम् अघोषयिष्यन् अघोषयिष्यः अघोषयिष्यतम् अघोषयिष्यत अघोषयिष्यम् अघोषयिष्याव अघोषयिष्याम आत्मनेपदपक्षे अघोषयिष्यत अघोषयिष्येताम् अघोषयिष्यन्त अघोषयिष्यथाः अघोषयिष्येथाम् अघोषयिष्यध्वम् अघोषयिष्ये अघोषयिष्यावहि अघोषयिष्यामहि इति इमानि रूपाणि अत्र भवन्ति अग्रे सैद्धान्तिकः कश्चन विशेषः उच्यते लिङ्गादिति व्याख्याता कथयति तत्र मूलं पश्यामश्चेत् तत्र उच्यते घुषिरविशब्दने इति सूत्रे अविशब्दने इति निषेधः लिङ्गात् अनित्योऽस्य णिच् अत्र किमुच्यते घुषिः विशब्दनार्थे यः अस्ति सः स्वार्थिकणिचं भजते एवं खलु परन्तु अयं धातुः तु अविशब्दनार्थेऽपि भवति खलु इति सूत्रे उच्यते घुषिरविशब्दने कथयति इति सूत्रे अविशब्दने इति निषेधात् इति निषेधः लिङ्गात् इति निषेधात् लिङ्गात् अनित्योऽयं णिच् तत्र व्याख्याता कथयति इण्निषेधप्रकरणे अविशब्दने इति सूत्रम् अविशब्दनार्थकात् घुषधातोः निष्ठायाम् इण् स्यात् इति तदर्थः यथा घुष्टा रज्जुः प्रसारिता इत्यर्थः अविशब्दने इति किम् तस्य सूत्रस्य प्रत्युदाहरणमुच्यमानमस्ति कस्य घुषिरविशब्दने
तस्य अर्थः उदाहरणं प्रत्युदाहरणं चर्चा च विद्यमाना जायमाना वर्तते। यतोहि तस्य पूर्णतया अवगमनानन्तरमेव अत्रत्यः सिद्धान्तः परिस्फुटः भविष्यति। कथयति अविशब्दने इति किम्? अवघुषितं वाक्यं प्रतिज्ञातमित्यर्थः। अत्र विशब्दनार्थकत्वात् न इणनिषेधः इति स्थितिः। तत्र विशब्दनार्थकस्य घुषधातोः चौरादिकत्वेन नियमान्निच व्यवधानात् ततः परानिष्ठा नास्त्येवेति इणनिषेधे विशब्दनपर्युदासो व्यर्थः सन् चौरादिकस्य अस्य विशब्दनार्थकस्य घुषेः णिचो विकल्पं गमयति। एवं खलु। एवञ्च अवघुषितं वाक्यमित्यत्र चौरादिकघुषेर्विशब्दनार्थकस्य निष्ठायाम् इण्निषेधो नेति भाष्ये स्पष्टम्। एवं खलु। अतः एतादृशसिद्धान्तेन प्रकृते णिचः अनित्यता ज्ञाप्यते। अतः णिजभावपक्षे अत्र णिजभावपक्षे अपि अत्र रूपाणि ज्ञातव्यानि। तस्य एकं रूपं दत्तमस्ति मूले लटः घोषति, घोषति, घोषतः, घोषन्ति, घोषसि, घोषथः, घोषथ, घोषामि, घोषावः, घोषामः। लिटि जुघोष, जुघुषतुः, जुघुषुः, जुघोषिथ, जुघुषथुः, जुघुष, जुघोष, जुघुषिव, जुघुषिम। लुटि घोषिता, घोषितारो, घोषितारः, घोषितासि, घोषितास्थः, घोषितास्थ, घोषितास्मि, घोषितास्वः, घोषितास्मः। लृटि घोषिष्यति, घोषिष्यतः, घोषिष्यन्ति, घोषिष्यसि, घोषिष्यथः, घोषिष्यथ, घोषिष्यामि, घोषिष्यावः, घोषिष्यामः। लोटि घोषतु, घोषतात्, घोषतां, घोषन्तु, घोष, घोषतात्, घोषतं, घोषत, घोषाणि, घोषाव, घोषाम। लङि अघोषत्, अघोषताम्, अघोषन्, अघोषः, अघोषतम्, अघोषत, अघोषम्, अघोषाव, अघोषाम। ततः विधिलिङि घोषेत, घोषयतां, घोषेयुः, घोषेः, घोषेतं, घोषेत, घोषेयं, घोषेव, घोषेम। आश्रिलिङि घुष्यात्, घुष्यास्तां, घुष्यासुः, घुष्याः, घुष्यास्तं, घुष्यास्त, घुष्यासं, घुष्यास्व, घुष्यास्म। लुङि कश्चन विशेषः उच्यमानः अस्ति। इरित्वादं वा व्याख्याता कथयति णिजभावपक्षे इति शेषः ननु। अस्तु, आदौ रूपाणि कथयामः, ततः अग्रिमं विचारं पश्यामः। तत्र अङः पक्षे रूपाणि भवन्ति। अघुषत्, अघुषताम्, अघुषन्, अघुषः, अघुषतम्, अघुषत, अघुषम्, अघुषाव, अघुषाम। अङाभावपक्षे अघोषीत्, अघोषिष्टाम्, अघोषिषुः, अघोषीः, अघोषिष्टम्, अघोषिष्ट, अघोषिषम्, अघोषिष्व, अघोषिष्म। एवं खलु। ततः तत्र अग्रे कथयन्नस्ति ण्यन्तस्य तु अजूघुषत्। तानि तु रूपाणि अस्माभिः उक्तानि एव, वा न वा? अस्तु, ततः अनन्तरं व्याख्याता किं कथयति इति पश्यामः। ननु इरित्वादेव णिजविकल्पे सिद्धे घुषिरविशब्दने इति इण्निषेधसूत्रे अविशब्दने इति पर्युदासस्य णिजविकल्पज्ञापकत्वाश्रयेण क्लेशो भाष्ये व्यर्थः इति चेत् न। अतएव भाष्यात् इरित्वाभावविज्ञानात्। ओह, तथा वा? नाम इरित्वं नास्ति अस्य इति। एवञ्च घुषिरविशब्दने इत्यत्र घुषिः इत्यस्य इकानिर्देशमाश्रित्य प्रथमान्तत्वम् एव आश्रयणीयम्। एवं खलु। घुषिः इत्यस्य इकानिर्देशमाश्रित्य प्रथमान्तत्वम् आश्रयणीयम् इति कथयति। घुषिः विशब्दने, ओहो, तथा नाम घुषिर्विशब्दने नाम विसर्गस्य रेफ नाम सन्धिः अस्ति नाम इत्यर्थः। घुषिर्विशब्दने इति अस्ति, घुषिः इत्येव अस्ति इति कथयति भाष्यप्रामाण्यम् आदाय।
कथयति इरित्वाद् अङ् वा इति मूलं तु भाष्यविरोधात् उपेक्ष्यमेव इत्यास्तां तावत् न इरित्वाद् अङ् इति यदुक्तं दीक्षितेन तस्य उपेक्षा कर्तव्या भाष्यविरुद्धः भवति अयं सिद्धान्तः इति भावः। अस्तु, एतावान् कश्चन विशेषः अत्र वर्तते। इदानीम् अग्रे अत्र द्रष्टव्यं लृङि रूपाणि उक्तानि वा? लिङि अघोषिष्यत्, अघोषिष्यताम्, अघोषिष्यन्, अघोषिष्यः, अघोषिष्यतम्, अघोषिष्यत, अघोषिष्यम्, अघोषिष्याव, अघोषिष्याम इति इमानि रूपाणि अत्र ज्ञेयानि। अस्तु, अग्रे किं कथयति इति पश्यामः। कथयति आङ्ः क्रन्दसातत्ये इति। कोऽर्थः? व्याख्याता कथयति आङ्ः परः क्रन्दधातुः आह्वानसातत्ये अर्थे णिचन् लभते इत्यर्थः। यद्वा आङ् इत्यनन्तरं घुषिरित्यनुवर्तते तथा वा क्रन्दसातत्ये इत्यर्थनिर्देशः तदाह अन्येत्विति। अस्तु, तत्र अन्येषां मतं वर्तते। आदौ वयम् आङ् उपसर्गपूर्वकात् क्रन्दधातोः रूपाणि एव वदामः। मूले तत्र इदमपि उक्तं भौवादिकः क्रन्दधातुः आह्वानार्थे उक्तः सः एव आङ् पूर्वकः णिचन् लभते सातत्ये इत्यर्थः। आक्रन्दयति इति धातुः भवति। सम्यक्। यद्वा इत्यतः व्याख्यायां पुनः विचारं करिष्यामः। आक्रन्दयति इत्यादीनि रूपाणि आदौ वदामः। लटिपरस्मैपदपक्षे आक्रन्दयति, आक्रन्दयतः, आक्रन्दयन्ति, आक्रन्दयसि, आक्रन्दयथः, आक्रन्दयथः, आक्रन्दयामि, आक्रन्दयाव, आक्रन्दयामः। आत्मनेपदपक्षे आक्रन्दयते, आक्रन्दयेते, आक्रन्दयन्ते, आक्रन्दयसे, आक्रन्दयेथे, आक्रन्दयद्धे, आक्रन्दये, आक्रन्दयावहे, आक्रन्दयामहे। लिटि परस्मैपदपक्षे आक्रन्दयाञ्चकार, आक्रन्दयाञ्चक्रतुः, आक्रन्दयाञ्चक्रुः, आक्रन्दयाञ्चकर्थ, आक्रन्दयाञ्चक्रतुः, आक्रन्दयाञ्चक्र, आक्रन्दयाञ्चकार, आक्रन्दयाञ्चकर, आक्रन्दयाञ्चकृव, आक्रन्दयाञ्चकृम। भुवि लिटि आक्रन्दयां बभूव, आक्रन्दयां बभूवतुः, आक्रन्दयां बभूवुः, आक्रन्दयां बभूविथ, आक्रन्दयां बभूवथुः, आक्रन्दयां बभूव, आक्रन्दयां बभूव, आक्रन्दयां बभूविव, आक्रन्दयां बभूविम। असि लिटि आक्रन्दयामास, आक्रन्दयामासतुः, आक्रन्दयामासुः, आक्रन्दयामासिथ, आक्रन्दयामासतुः, आक्रन्दयामास, आक्रन्दयामास, आक्रन्दयामासिव, आक्रन्दयामासिम। आत्मनेपदपक्षे आक्रन्दयाञ्चक्रे, आक्रन्दयाञ्चक्राते, आक्रन्दयाञ्चक्रिरे, आक्रन्दयाञ्चकृषे, आक्रन्दयाञ्चक्राथे, आक्रन्दयाञ्चकृड्भे, आक्रन्दयाञ्चक्रे, आक्रन्दयाञ्चकृवहे, आक्रन्दयाञ्चकृमहे। लुटि परस्मैपदपक्षे आक्रन्दयिता, आक्रन्दयितारौ, आक्रन्दयितारः, आक्रन्दयितासि, आक्रन्दयितास्थः, आक्रन्दयितास्थ, आक्रन्दयितास्मि, आक्रन्दयितास्वः, आक्रन्दयितास्मः। आत्मनेपदपक्षे आक्रन्दयिता, आक्रन्दयितारौ, आक्रन्दयितारः, आक्रन्दयितासे, आक्रन्दयितासाथे, आक्रन्दयिताद्भे, आक्रन्दयिताहे, आक्रन्दयितास्वहे, आक्रन्दयितास्महे। लृटि परस्मैपदपक्षे आक्रन्दयिष्यति, आक्रन्दयिष्यतः, आक्रन्दयिष्यन्ति, आक्रन्दयिष्यसि, आक्रन्दयिष्यथः, आक्रन्दयिष्यथः, आक्रन्दयिष्यामि, आक्रन्दयिष्यावः, आक्रन्दयिष्यामः। आत्मनेपदपक्षे आक्रन्दयिष्यते, आक्रन्दयिष्येते, आक्रन्दयिष्यन्ते, आक्रन्दयिष्यसे, आक्रन्दयिष्येथे, आक्रन्दयिष्यद्धे, आक्रन्दयिष्ये, आक्रन्दयिष्यावहे, आक्रन्दयिष्यामहे इति लृटि रूपाणि भवन्ति। अद्यतनपाठः अत्रैव उपसंह्रियते। इतः अग्रे रूपाणि अग्रिमे पाठे वयं वदिष्यामः। श्रौत्रार्हन्ति जणैर्गुण्यैर्महर्षिभिरहर्दिवं तोष्टूयमानोऽप्यगुणो विभुर्विजयते तरां
पूर्वार्धे कथितास्तुर्यपञ्चमाध्यायवर्तिनः प्रत्यया अथ कथ्यन्ते तृतीयाध्यायगोचराः। एवञ्च चुरादिप्रकरणस्यास्य अस्माकं क्रमे एषः 24तमः पाठः सम्पन्नतां गतः। नमः सर्वेभ्यः श्रोतृभ्यः भवद्भ्यः।